वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः। अद्य हलोनन्तरासंयोगः इति सूत्रस्य द्वितीय पाठ्यांशभागं स्वीकृत्य मया अध्याप्यते। एवं मुखनासिकावचनोनुनासिकः इति सूत्रमधिकृत्यापि मया अध्याप्यते। अद्यतन पाठस्य मुख्याः अंशाः एवं वर्तन्ते। बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा इति पक्षोऽपि निर्दुष्टः इति विव्रियते। बहूनामेव हलां संयोगसंज्ञा इति पक्षे मस्ट् धातोः यः संयोगादिलोपः न सिद्ध्यति इति दोषः उक्तः सः वार्यते। एवं अविशेषेण संयोगसंज्ञा विज्ञास्यते द्वयोः बहूनामेव इति। एवं बहूनामेव संयोगसंज्ञा इति पक्षे संस्वर्शिष्ट संस्वर्यते गोमान् करोति निर्ग्लानः इत्यादौ यः दोषः प्रदर्शितः सोऽपि वार्यते। एवं स्वरैरनन्तरहितवचनम् इति वार्तिकस्य आरम्भः। एवं तेन वार्तिकेन अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः भवन्ति इति वक्तव्यं। न वा अतज्जातीयव्यवायात् इति वार्तिकम्। स्वरैरनन्तरहितवचनम् इति वार्तिकं नारब्धव्यम् इति वार्तिकप्रत्याख्यानप्रकारः। अनन्तरं मुखनासिकावचनोनुनासिकः इति सूत्रस्य अर्थः। तत्र मुखनासिकावचनः इत्यत्र कथं समासः, मुखशब्दस्य नासिकाशब्दस्य च किं प्रयोजनम्, एते विषयाः विव्रियन्ते। अन्ते वस्तुतः अस्मिन् सूत्रे मुखग्रहणं नावश्यकमिति मुखग्रहणप्रत्याख्यानपरभाष्यं निरूप्यते। अनन्तरम् अस्मिन् सूत्रे मुखनासिकावचनोनुनासिकः इति सूत्रे यः इतरेतराश्रयदोषः उक्तः सः परिह्रियते। इदानीम् उपोद्घातरूपेण अस्मिन् पाठ्यांशे ये विषयाः प्रस्तूयन्ते तेषां विषयाणां संग्रहरूपेण विवरणम् इदानीं मया दीयते। पूर्वस्मिन् पाठ्यांशे बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा भवति इति पक्षोऽपि निर्दुष्टः इति इदानीं विव्रियते। तर्हि बहूनां हलां यदि संयोगसंज्ञा क्रियते तर्हि मङ्क्ता मङ्क्तुम् इत्यादौ संयोगादिलोपः कथं सिद्ध्यति इति प्रश्नः वर्तते। तत्र अन्त्यादचः परत्वेन कृते नुमागमे मनसुजु इति जाते नकार सकार जकाराणां संयोगसंज्ञायां सकारस्य संयोगादित्वाभावात् कथं संयोगादिलोपः सिद्ध्यति इति शङ्का वर्तते। तत्र वार्तिककारैः उक्तम् अन्त्यात् पूर्वो मित् मस्जेरन्त्यात् पूर्वो मित् अनुषङ्ग संयोगादिलोप सिद्ध्यर्थमिति वार्तिकं वर्तते। तत्र तेन वार्तिकेन अयं दोषः परिह्रियते। कथमित्युक्तौ मस्ज् धातोः अन्त्यात् वर्णात् पूर्वः अयं मित् नुमागमः क्रियते। नाम सकारजकारयोः मध्ये अयं नुमागमः आगतः मस्नुजु इति। इदानीं बहूनां हलां संयोगसंज्ञायामपि नकार सकार जकाराणां समुदायस्य संयोगसंज्ञायाः सद्भावात् संयोगादित्वात् सकारस्य स्कोः इति सूत्रेण सलोपः सिद्ध्यति। एवं रीत्या बहूनाम् आनन्तर्ये
बहूनामेव हलां संयोगसंज्ञा इति पक्षोऽपि निर्दुष्टः इति अयं पक्षः निरूपितः। अनन्तरम् अविशेषेण संयोगसंज्ञा भवतु इति भाष्यकारैः उक्तम्। बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा अस्तु अथवा द्वयोः संयोगसंज्ञा भवतु इति। तर्हि बहूनामेव संयोगसंज्ञा इति पक्षे यथा मस्ज् धातोः दोषः वारितः एवं संस्वरशिष्ट संस्वर्यते इत्यादावपि ते दोषाः वार्यन्ते। उदाहरणार्थं संस्वरशिष्टा इत्यत्र बहूनामेव हलां संयोगसंज्ञा इति पक्षे धातोः संयोगादित्वाभावात् कथं तत्र इडागमः ऋतश्च संयोगादेः इति सूत्रेण सीयुटः इडागमः कथं सिद्ध्यति इति प्रश्नः वर्तते। तत्र वारणम् एवं क्रियते, अंगेन संयोगादिं विशेषयिष्यामः इति भाष्यकाराणां वचनं वर्तते। अंगस्य संयोगादेः इति व्याख्यया तत्र दोषः परिह्रियते। कथं तत्र दोषः परिह्रियते इति परिहरणप्रकारः तस्मिन् सन्दर्भे मया उच्यते। अनन्तरं स्वरैरनन्तरहितवचनम् इति वार्तिकम् आरब्धम्। स्वराः नाम अचः। अज्भिः अव्यवहिताः ये हलः ते एव संयोगसंज्ञा भवन्ति इति वक्तव्यम्। ये अज्भिः व्यवहिताः ते संयोगसंज्ञा न भवन्ति, तेषामपि संयोगसंज्ञा प्राप्ता, तेषां संयोगसंज्ञा वारणाय अज्भिः अव्यवहितहलामेव संयोगसंज्ञा भवति इति वक्तव्यमिति। तर्हि अज्भिः व्यवहितहलां संयोगसंज्ञायां को दोषः भवति इत्युक्तौ पचति पनसम् इत्यत्र सकारस्य संयोगादिलोपप्रसक्तिः इति दोषः प्रस्तुतः। वस्तुतः इदं वार्तिकं नारब्धव्यं। कुतः इत्युक्तौ न वा अतज्जातीयव्यवायात् इति वार्तिकम् उक्तम्। तत्र हलः तज्जातीया भवन्ति, अचः अतज्जातीया भवन्ति। अतज्जातीयैः अज्भिः व्यवायात् अत्र पनसम् इत्यत्र अकारेण व्यवधाने संयोगसंज्ञा न भवति इति तत्र परिहारः वार्तिकारैरेव उक्तः। अतः स्वरैरनन्तरहितवचनमिति वार्तिकं पृथक् नारब्धव्यमित्युक्तम्। अनन्तरं मुखनासिकावचनोनुनासिकः इति सूत्रस्य सामान्यतः कः अर्थः, एवं मुखनासिकावचनः इत्यत्र कथं समासः वर्णनीयः, तत्र सिद्धान्तकौमुदीरीत्या कथं समासः, अनन्तरं भाष्यकाररीत्या कथं समासः इति विवरणरूपेण तत्र उच्यते। एवं मुखशब्दस्य प्रयोजनं किं, नासिकाशब्दस्य प्रयोजनं किम् इत्यपि तत्र प्रयोजनं दीयते। अनन्तरं वस्तुतः मुखग्रहणं नावश्यकमिति नासिकावचनोनुनासिकः इति सूत्रेणैव अलमिति मुखशब्दप्रत्याख्यानमपि प्रदर्श्यते। अन्ते इतरेतराश्रयः नाम अन्योन्याश्रयः अस्मिन् सूत्रे यः प्रसक्तः तस्य परिहारोऽपि उच्यते। एते विषयाः उपोद्घाते मया उक्ताः। एतावत्पर्यन्तं बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा भवति इति एकः पक्षः, द्वयोः संयोगसंज्ञा इति अपरः पक्षः इति पक्षद्वयं प्रदर्शितम्। इदानीम् इदं पृच्छ्यते, अयं द्विविधः अर्थः, बहूनामेव संयोगसंज्ञा, द्वयोः संयोगसंज्ञा इति इदं पक्षद्वयं यथाश्रुतसूत्रादेव लभ्यते वा उत एकस्य अर्थस्य सिद्ध्यर्थं कश्चन प्रयत्नः कर्तव्यो वा इति प्रश्नः वर्तते। अत्रेदं समाधानं पक्षद्वयमपि यथाश्रुतसूत्रादेव लभ्यते इति। तत्र अनन्तराः इत्यत्र विग्रहप्रदर्शने विशेषः वर्तते। एकविधविग्रहप्रदर्शने एकविधः अर्थः, अन्यविधविग्रहप्रदर्शने अन्यविधः अर्थः इति अर्थद्वयं लभ्यते। पश्यन्तु, अत्र
అవిద్యమానం అంతరం ఏషాంతే అనంతరాః ఇతి విగ్రహः ప్రథమతయా ఉక్తः. తత్ర అంతరం నామ వర్ణశూన్యకాలः అర్థः. అవిద్యమానం అంతరం వర్ణశూన్యకాలः ఏషాం హలాం తే సంయోగసంజ్ఞా భవంతి ఇతి సూత్రస్య అర్థः. ఏవంచ హలాం బహూనాం సంయోగసంజ్ఞా అనేన విగ్రహేణ లబ్ధా. ద్వితీయः విగ్రహः అవిద్యమానా అంతరా ఏషాంతే అనంతరాః ఇతి. అంతరా ఇత్యుక్తౌ మధ్యే ఇత్యర్థः. ద్వయోః మధ్యే ఏ ఇతరవర్ణాः న భవంతి తయోః వర్ణయోః సంయోగసంజ్ఞా భవతి ఇత్యర్థः లభ్యతే. అతः అనేన విగ్రహేణ అవిద్యమానా అంతరా మధ్యార్ధక అంతరాశబ్దేన బహువ్రీహి సమాసే ద్వయోః ద్వయోః సంయోగసంజ్ఞా భవతి ఇత్యర్థः లభ్యతే. అతः బహూనామేవ సంయోగసంజ్ఞా ఇతి పక్షः, ద్వయోః ద్వయోః సంయోగసంజ్ఞా ఇతి పక్షः అర్ధద్వయమపి సూత్రాదేవ లభ్యతే ఇతి అత్ర ఉక్తం. అనంతరం మహాభాష్యే ఏముక్తం, ద్వితీయ విగ్రహేపి అవిద్యమానా అంతరా ఏషాంతేతి ద్వితీయ విగ్రహేపి బహూనామేవ సంయోగసంజ్ఞా ప్రాప్నోతి. యదా ద్వయోః ద్వయోః అంతరా న కించిత్ భవతి తదా బహూనామేవ సంయోగసంజ్ఞా ప్రాప్నోతి. అతః విగ్రహద్వయేపి బహూనామేవ సంయోగసంజ్ఞా స్యాత్ ఇది మహాభాష్యకారైః ఉక్తం. ఏవముక్త్వా మహాభాష్యకారైః ఉక్తం అస్తు సముదాయస్యేవ సంయోగసంజ్ఞా. బహూనాం హలాం ఆనంతర్యే బహూనామేవ సంయోగసంజ్ఞా భవతు ఇత్యుక్తం. ఏవంచ ఇదానీం ఇదం స్థితం భవతి బహూనాం హలాం ఆనంతర్యే బహూనామేవ సంయోగసంజ్ఞా ఇతి. ఇదానీం ఆలోచనీయం బహూనామేవ సంయోగసంజ్ఞా ఇతి పక్షే ఏ దోషాः ప్రసక్తాः తే వారణీయాः, అవశ్యం వార్యంతే. ఇదానీం బహూనాం హలాం ఆనంతర్యే బహూనామేవ సంయోగసంజ్ఞా భవతి ఇతి పక్షే మంక్తా మంక్తుం ఇత్యాదౌ దోషः ప్రసజ్యతే. కథమితి చేత్ ఉచ్యతే మస్జ్ ధాతోః తృచ్ ప్రత్యయే మస్జినసోర్ఝలి ఇతి సూత్రేణ నుమాగమే మిదచోంత్యాత్ పరః ఇతి సూత్రేణ అంత్యాదచః పరత్వేన నుమాగమే కృతే మనసుజు త్రు మనసుజు తుం ఇతి జాతే. ఇదానీం బహూనామానంతర్యే బహూనామేవ హలాం సంయోగసంజ్ఞా ఇతి పక్షే అత్ర నకార సకార జకారాణాం ఆనంతర్యం అస్తి. ఏవంచ సంయోగసంజ్ఞా నకార సకార జకారాణాం సముదాయస్యేవ భవతి. సంయోగాదిత్వం నకారస్యేవ వర్తతే, సకారస్య నాస్తి. అతః స్కో సంయోగాద్యోరంతే చాది సూత్రేణ సకారస్య లోపः కథం భవతి ఇది ప్రశ్నः వర్తతే. తత్ర సమాధానం వార్తికకారైః ఏవముక్తం మస్జేర్ అంత్యాత్ పూర్వో మిత్ అనుషంగ సంయోగాదిలోప సిద్ధ్యర్థం ఇతి. అయం నుమాగమః మస్జ్ ధాతోః యః నుమాగమః సః మిదచోంత్యాత్ పరః ఇతి సూత్రేణ అంత్యాదచః పరః న భవతి, కింటు అంత్యాద్ వర్ణాత్ పూర్వః భవతి ఇతి వార్తికస్య అర్థः. ప్రయోజనం అనుషంగలోపः ఏవం సంయోగాదిలోపశ్చ. అనుషంగः ఇత్యస్య నకారः ఇతి పూర్వాచార్యాణాం సంజ్ఞా. నకారలోపసిద్ధ్యర్థం ఏవం సంయోగాదిలోపసిద్ధ్యర్థం చ మస్జేః మిత్ నుమాగమः అంత్యాత్ పూర్వత్వేన వక్తవ్యः ఇతి సూత్రస్య అర్థः, వార్తికస్య అర్థः ఫలితः. ఇదానీం అనుషంగలోపస్య అత్రైవ ఉదాహరణం దీయతే. మస్జ్ ధాతోః తృచ్ ప్రత్యయే మస్జ్ తృ ఇతి స్థితే అత్ర
किङित् प्रत्यय परकत्वाभावात् नकारलोपः मास्तु। यदा क्तप्रत्ययः कृतः मस्य धातोः तदानीं यदि नुमागमः मेदचोन्त्यात् परः इति सूत्रेण अन्त्यादचः परत्वेन कृतश्चेत् तदानीं मनसुजु त इति स्थिते तत्र अनिदितां हल उपधाय किङिति इति सूत्रेण नकारस्य लोपः वक्तव्यः, परन्तु उपधायां नकारः नास्ति, उपधायां सकार एव अस्ति। अतः अनुपधत्वात् नकारस्य अनिदितामिति सूत्रेण लोपः न स्यात्। अतः अनेन वार्तिकेन अन्त्यात् वर्णात् पूर्वत्वेन यदि नुमागमः कृतश्चेत् तदानीं मस् नु जु त इत्यवस्थायां किङित् प्रत्ययपरकत्वेन उपधायां नकारस्य सद्भावेन अनुषङ्गस्य तस्य अनिदितामिति सूत्रेण लोपः सिद्ध्यति। तत्र न कापि अनुपपत्तिः। एवञ्च प्रकृते अन्त्यात् वर्णात् पूर्वत्वेन यदि नुमागमः कृतश्चेत् तदानीं मसनुजु तृ इत्यवस्थायां बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा अंगीकारेपि तत्र संयोगादित्वं सकारे वर्तते इति कृत्वा स्कोस् संयोगाद्योरन्ते च सूत्रेण सकारस्य लोपः सिद्ध्यति, न कोऽपि दोषः। अतः अन्त्यात् पूर्वो मस्जेः इति वार्तिकं यदि आरभ्यते तदा न कोऽपि दोषः इति मन्तव्यम्। अथवा अविशेषेण संयोगसंज्ञा विधीयते इति महाभाष्ये उक्तम्। तत्र बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा भवति इति एकः पक्षः, द्वयोः अपि संयोगसंज्ञा भवति इति अपरः पक्षः। तत्र विशेषो नास्ति, पक्षद्वयमपि अङ्गीक्रियते, द्वयोरपि संयोगसंज्ञा। एवञ्च इदानीं किं भवति, मङ्क्ता मङ्क्तुमित्यत्र संयोगादिलोपसिद्ध्यर्थं मस्जेरन्त्यात् पूर्वः इति वार्तिकं नारब्धव्यम्। कुतः इत्युक्तौ तत्र नुमागमः मेदचोन्त्यात् परः इति सूत्रेण अन्त्यादचः परत्वेनैव क्रियतां, न कोऽपि दोषः। तदानीं किं भवति, मनसुजु तृ इति भवति। तत्र नकार सकार जकाराणां त्रयाणां हलां सन्निवेशः भवति। तत्र नकार सकारयोरपि संयोगसंज्ञा वर्तते, सकार जकारयोरपि संयोगसंज्ञा वर्तते। तत्र सकार जकारयोः या संयोगसंज्ञा तामादाय स्कोस् संयोगाद्योरन्ते च इति सूत्रेण सलोपः सिद्ध्यति। अतः इदं वार्तिकम् अन्त्यात् पूर्वो मस्जेः मिदनुषङ्ग संयोगादिलोपसिद्ध्यर्थमिति वार्तिकं नैव आश्रयणीयमिति भाष्यकाराणाम् आशयः। अनन्तरम् एवम् उच्यते, बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा इति पक्षे तत्र मङ्क्ता मङ्क्तुम् इत्यादौ दोषः परिहृतः। तत्र अन्त्यात् पूर्वो मस्जेः इति वार्तिकम् अनुसृत्य दोषः परिहृतः। एवमेव निर्ग्लायात् निर्ग्लेयात् इत्यादावपि दोषः परिह्रियते। तत्र बहूनां हलां संयोगसंज्ञायामपि न कोऽपि दोषः। कथम् इत्युक्तौ तत्र निरित्युपसर्गपूर्वक ग्लै धातोः ल्युट् प्रत्यये निर्ग्ला अन इति जाते तत्र रेफ गकार
लकाराणां समुदायः वर्तते निर्ग्लानमिति भवति ल्युट् प्रत्यये तत्र नकाप्यनुपपत्तिः परन्तु निर् इत्युपसर्गपूर्वक ग्लै धातोः आशीर्लिङि टिप् प्रत्यये इतश्च इति इकारलोपे यासुडागमे सुडागमे स्कोहिति सकारद्वयस्य लोपे निर्ग्लायात् इति स्थिते रेफ गकार लकाराणां सन्निवेशः भवति। तत्र त्रयाणां सन्निवेशे त्रयाणामेव संयोगसंज्ञायां धातोः संयोगादित्वाभावात् कथं वान्यस्य संयोगादेः इति सूत्रेण एत्वं सिद्ध्यति निर्ग्लेयात् इति रूपं कथं सिद्ध्यति इति प्रश्नः तदवस्थितः वर्तते। अत्रेदं समाधानम् अत्र महाभाष्ये एवम् उक्तम् अङ्गेन संयोगादिं विशेषयिष्यामः इति अंगस्य संयोगादेः इति वदामः। एवञ्च अंगस्य संयोगादिः इत्युक्तौ ग्ला इति धातुः भवति यतः गकार लकार हल् द्वयं वर्तते तत्र अंगस्य संयोगादिः धातुः वर्तते इति कृत्वा तत्र वान्यस्य संयोगादेः इति यत्वप्रवृत्तौ न किञ्चित् बाधकम् इति। परन्तु इयं शङ्का तु अनुवर्तते एव। बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञायां तत्र गकारलकारयोः संयोगसंज्ञायाः अभावात् अंगस्य संयोगादिः धातुः कथं भवति इति प्रश्नः अस्ति। तत्रेदं समाधानं प्रदीपे उक्तं। तत्र संज्ञा यत्र कुत्रापि कार्यार्था भवति। अत्रापि संयोगसंज्ञायाः कार्यार्थत्वमिति वक्तव्यम्। एवञ्च अत्र त्रयाणां हलां सन्निवेशे त्रयाणामेव हलां संयोगसंज्ञायां किमपि प्रयोजनं नास्ति। यदि द्वयोः हलोः गकारलकारयोः संयोगसंज्ञा स्यात् तर्हि किञ्चित् प्रयोजनं वर्तते। वान्यस्य संयोगादेः इति सूत्रेण एत्वप्रवृत्तिरेव प्रयोजनम्। अतः संयोगसंज्ञायाः कार्यार्थत्वात् अत्र द्वयोः हलोः संयोगसंज्ञायाः प्रवृत्तिः अस्ति। हेत्वं प्रवर्तते न कोऽपि दोषः इति भाष्यकारैः उक्तम्। बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा इति पक्षे तत्र निर्ग्लेयात् निर्ग्लायात् इत्यत्र दोषवारणं कृतं। तथैव संस्वरिशिष्टा इत्यत्रापि दोषः वार्यते। तत्र किमुक्तं? समित्युपसर्गपूर्वक सुरुधातोः आशीर्लिङि संस्वृ सीयुसूता इत्यवस्थायां तत्र ऋतश्च संयोगादेः इति सूत्रेण इडागमेन भाव्यम्। परन्तु अत्र मकार सकार वकाराः त्रयः हलः सन्ति। बहूनां सन्निवेशे बहूनामेव हलां संयोगसंज्ञा इति पक्षे धातोः संयोगादित्वाभावात् कथं ऋतश्च संयोगादेः इति सूत्रेण लिङ्गः इडागमः भवति। संस्वरिशिष्टा इति रूपं कथं सिद्ध्यति इति प्रश्नः। तत्र पूर्ववदेव समाधानम् अंगेन संयोगादिं विशेषयिष्यामः इति अंगस्य संयोगादेः इति। पूर्ववदेव संज्ञायाः कार्यार्थत्वात् द्वयोः हलोः संयोगसंज्ञा भवत्येव। एवमेव संस्वर्यते इत्यत्र गुणोर्थिसंयोगाद्योः इति गुणः कथं भवति? तत्र धातोः संयोगादित्वं नास्ति किल। मकार सकार वकाराणां सन्निवेशे तेषामेव संयोगसंज्ञायाः सद्भावात् मकारस्यैव संयोगादित्वम् अस्ति, धातोः संयोगादित्वं नास्ति किल इति प्रश्नः। अत्रापि अंगेन संयोगादिं विशेषयिष्यामः अंगस्य संयोगादेः इति। एवञ्च तत्र तत्र दोषवारणं कृतम्। इदानीं गोमान् करोति यवमान् करोति इत्यादौ गोमन् तु करोति यवमन् तु करोति इत्यवस्थायां तत्र नकार तकार ककाराणां सन्निवेशे तेषां
त्रयाणां हलामेव यदि संयोगसंज्ञा स्यात् तर्हि नकारतकारयोः संयोगसंज्ञायाः अभावात् तकारस्य संयोगान्तत्वाभावात् संयोगान्तस्य लोपः इति सूत्रेण लोपः न प्राप्नोति किल इति। तत्रेदं समाधानं पदेन संयोगान्तं विशेषयिष्यामः पदस्य संयोगान्तस्य इति। पदस्य संयोगान्तत्वात् न दोषः। एवं निर्ग्लानः इत्यत्र निरित्युपसर्गपूर्वकग्लैधातोः क्तप्रत्यये आत्वे निर्ग्लात इत्यवस्थायां संयोगादेरातोधातोर्यण्वतः इति सूत्रेण निष्ठानत्वेन भाव्यं। परन्तु रेफ गकार लकाराणां सन्निवेशे त्रयाणामेव संयोगसंज्ञायां गकार लकारयोः संयोगसंज्ञायाः अभावे धातोः संयोगादित्वाभावात् कथं निष्ठानत्वम् इति प्रश्नः वर्तते। अत्रापि समाधानमिदं धातुना संयोगादिं विशेषयिष्यामः धातोः संयोगादेः इति। अतः न कोऽपि दोषः। बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा इति पक्षेपि न कोऽपि दोषः भवति इति कृत्वा अयं पक्षः निर्दुष्टः। इदानीं स्वरानन्तरहितवचनम् इति वार्तिकम् आधारीकृत्य मया विषयः प्रस्तूयते। स्वरैरनन्तरहितवचनम् इति वार्तिकम् अत्र महाभाष्ये प्रस्तुतं वर्तते। स्वराः नाम अचः अर्थः। अज्भिः अव्यवहिताः हलः संयोगसंज्ञा भवन्ति इति वक्तव्यम्। यदि नोच्यते तर्हि को दोषः? तर्हि अज्भिः व्यवहितानां हलामपि संयोगसंज्ञा स्यात्। तर्हि को दोषः? पचति पनसम् इत्यत्र सकारमकारयोरपि अकारेण व्यवधानेपि संयोगसंज्ञा स्यात्। सकारमकारयोः पचति पनसम् इत्यत्र सकारमकारयोः संयोगसंज्ञायां को दोषः इत्युक्तौ स्कोस् संयोगाद्योरन्ते च इति सूत्रेण पदान्ते संयोगस्य आदिभूतस्य सकारस्य लोपापत्तिः दोषः। अतः स्वरैः अनन्तरहितवचनम् इति वक्तव्यमिति वार्तिकाराणाम् आशयः। अत्र इयं शङ्का वर्तते, अयि भोः सूत्रे अनन्तराः इति वर्तते। ये अव्यवहिताः तेषामेव किल संयोगसंज्ञा विहिता। अत्र अकारेण व्यवधानं वर्तते, कथं संयोगसंज्ञा इति। तत्रेदं समाधानं व्यवहितेऽपि आनन्तर्यं लोके दृश्यते यथा यमौ अनन्तरौ ग्रामौ इति। इमौ द्वौ ग्रामौ अव्यवहितौ इति अर्थः लभ्यते। परन्तु अनयोः ग्रामयोः मध्ये नद्यः वर्तन्ते, पर्वताश्च वर्तन्ते। एवञ्च व्यवधानेऽपि ग्रामौ अनन्तरौ इति प्रयोगः दृश्यते। एवमेव पचति पनसमित्यत्रापि सकारमकारयोरपि अकारेण व्यवधानेऽपि आनन्तर्यं वक्तुं शक्यते। एवञ्च संयोगसंज्ञा कर्तुं शक्यते। संयोगादिलोपापत्तिः दोषः। तर्हि इयं शङ्का वर्तते, भोः अनन्तराः इति किमर्थम् उपात्तम्? यदि व्यवहितेऽपि संयोगसंज्ञा प्रवर्तेत तर्हि अनन्तराः इति पदं किमर्थम् इत्युक्तौ अवश्यं वक्तव्यम्। एकस्य हलः संयोगसंज्ञा प्रतिषेधार्थम् अनन्तराः इति पदम् आवश्यकम्। किं प्रयोजनम् इत्युक्तौ इ एषा उवोषा इति। अत्र इजादेश्च गुरुमतोऽनृच्छः इति सूत्रेण आं प्रत्ययो मा भूत्। तदर्थम् अनन्तराः इति पदं कथमिति मया विव्रियते। तत्र इजादेश्च गुरुमतोऽनृच्छः इति सूत्रेण यः धातुः इजादिः भवति गुरुमांश्च भवति ततः लिटिपरे आं प्रत्ययः भवति। एधाञ्चक्रे इति रूपम्। एधधातोः लिटि एद्धुलु इति स्थिते अयं धातुः इजादिः भवति।
एवम् एकारः गुरुवर्णः इति कृत्वा गुरुमांश्च भवति। अतः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण आम् प्रत्यये एधाञ्चक्रे इति प्रयोगः सिद्धो भवति। एवं रीत्या इषधातोः लिटि उषधातोः लिटि इष्लु उष्लु इति स्थिते एकस्य हलः संयोगसंज्ञायां षकारस्यापि संयोगसंज्ञा वर्तते। एवञ्च यदा षकारस्यापि संयोगसंज्ञा वर्तते तदा संयोगे गुरु इति सूत्रेण इकारस्यापि गुरुसंज्ञा अस्ति उकारस्यापि गुरुसंज्ञा अस्ति। एवञ्च अनयोः धात्वोः इजादित्वात् गुरुमत्वाच्च लिटिपरेः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण आम् प्रत्ययः स्यात्। येषा वुवोष इत्यादि रूपाणि न सिद्ध्येयुः। अतः एकस्य हलः संयोगसंज्ञा प्रतिषेधार्थम् अनन्तराः इति पदम् उपात्तं सूत्रे। एवञ्च अनन्तराः हलः इत्युक्तत्वात् एकस्य हलः संयोगसंज्ञा न भवति। येषा वुवोषा इत्यादौ षकारस्य संयोगसंज्ञा नास्ति न कोऽपि दोषः। एवञ्च अनन्तरा इति शब्दस्य सार्धक्यं वर्तते वैयर्थ्यं नास्ति। एतावत्पर्यन्तं स्वरैरनन्तरहितवचनम् इति आरब्धव्यम् इत्युक्तम्। अज्भिः अव्यवहिताः हलः एव संयोगसंज्ञा भवन्ति इति। वस्तुतः इदं वार्तिकं नारब्धव्यमिति उच्यते। न वा अतज्जातीयव्यवायात् इति वार्तिकम् अत्र प्रवर्तते। अत्र अतज्जातीयेन अकारेण व्यवधानात् पचति पनसम् इत्यादौ सकारमकारयोः संयोगसंज्ञा न भवति। अत्र हलोनन्तरा संयोगः इति सूत्रे अनन्तराः हलः संयोगसंज्ञा भवन्ति इत्युच्यते। तत्र तज्जातीयाः हलः अतज्जातीयाः अचः। अतः पचति पनसमित्यादौ अतज्जातीयेन अकारेण व्यवधानात् तस्य अकारस्य अतज्जातीयत्वात् व्यवधायकत्वमेव भवति, अव्यवधायकत्वं न भवति। अतः तत्र व्यवधानात् तत्र संयोगसंज्ञा न भवति। अतः तत्र संयोगसंज्ञावारणार्थं स्वरैरनन्तरहितवचनमिति वार्तिकं नारब्धव्यम् इति आगतम्। तर्हि अनन्तरौ इमौ ग्रामौ इति प्रयोगः कथमुपपद्यते? तत्र ग्रामयोः आनन्तर्यम् इत्यस्ति किल। अतज्जातीयेन नदीसमूहेन पर्वतसमूहेन इत्यादि रीत्या व्यवधानं वर्तते किल इत्युक्तौ इदं समाधानं। ग्रामशब्दः बह्वर्थः वर्तते। ग्रामशब्दः शाला समुदाये वर्तते, ग्रामो दग्धः इति। मनुष्येषु वर्तते, ग्रामः आगतः इति। एवं रीत्या ग्रामस्य बह्वर्थत्वात् ग्रामशब्दार्थे नदयः नद्यः भवन्ति, पर्वताश्च भवन्ति। एवञ्च नदीनां पर्वतानां च ग्रामशब्दार्थत्वात् तज्जातीयत्वात् तैः व्यवधायकत्वं नास्ति। अतः अनन्तरौ इमौ ग्रामौ इति प्रयोगः उपपद्यते एव। इदानीं मुखनासिकावचनोनुनासिकः इति सूत्रमधिकृत्य मया अध्याप्यते। तत्र मुखनासिकावचनः अनुनासिकः इति द्विपदं सूत्रमिदम्। प्रथमतः सिद्धान्तकौमुदीरीत्या भवतां सर्वेषां सौकर्याय अर्थः मया वर्ण्यते। मुखसहिता नासिका मुखनासिका उच्यते उच्चार्यते इति वचनः, मुखनासिकया वचनः मुखनासिका वचनः। तदेव आधारीकृत्य अर्थः एवम् उक्तः। मुखसहितनासिकया उच्चार्यमाणो वर्णः अनुनासिकसंज्ञः भवति इति। इदानीं
भाष्यमतेन तत्र सूत्रार्थः इदानीं वर्ण्यते। महाभाष्ये एवम् आरब्धम्। मुखञ्च नासिका च अनयोः समाहारः मुखनासिकम्। वचनशब्दः करणल्युडन्तः इति वक्तव्यम्। उच्यते अनेनेति वचनः। मुखनासिकं वचनं यस्य सः मुखनासिका वचनः इति। परन्तु अत्र इयं शङ्का वर्तते। यदा समाहारद्वन्द्वः अस्माभिः कृतः तदानीं मुखनासिकवचनः इति प्रयोगेण भाव्यं। कथमित्युक्तौ मुखञ्च नासिका च अनयोः समाहारः इत्यर्थे तत्र चार्धे द्वन्द्वः इति समासे प्राणितूर्यसेनाङ्गानामिति एकवद्भावे मुखनासिकम् इति रूपं भवति। मुखनासिकं वचनं यस्य सः इत्यर्थे मुखनासिकवचनः इति रूपेण भाव्यं। परन्तु इदं समाधानं तत्र निपातनात् दीर्घः इति। तत्र सूत्रकार निपातनात् अत्र दीर्घः भवति, मुखनासिकावचनः इति प्रयोगः उपपद्यते। अथवा मुखनासिकम् आवचनं यस्य सः इति आवचनशब्देन समासः क्रियते। मुखनासिका आवचन अकसवर्णे दीर्घः इति सवर्णदीर्घे मुखनासिकावचनः इति प्रयोगः सिद्धः भवति। अथवा मुखद्वितीया नासिका मुखनासिका, अथवा मुखोपसंहिता नासिका मुखनासिका। शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसंख्यानमिति वार्तिकेन उत्तरपदलोपस्य कृतत्वात् मुखनासिका शब्दः जातः। इदानीं मुखनासिका वचनं यस्य सः मुखनासिका वचनः इति प्रयोगः कर्तुं शक्यते, न कोऽपि दोषः इति भाष्यकारमतरीत्या अत्र विग्रहः मया प्रदर्शितः। मुखनासिकावचनोनुनासिकः इत्यस्मिन् सूत्रे मुखशब्दस्य प्रयोजनं नासिकाशब्दस्य प्रयोजनं च वर्ण्यते। यदि मुखशब्दः नास्ति चेत् नासिकावचनोनुनासिकः इत्येव उच्यते चेत् नासिकया उच्चार्यमाणाः वर्णाः अनुनासिकसंज्ञाः स्युः इति सूत्रं भवति, सूत्रार्थः भवति। तदानीं किं भवति? यमानुस्वाराणामेव अनुनासिकसंज्ञा स्यात्, तेषां केवलनासिकया उच्चार्यमाणत्वात्। यमा नाम वर्गेषु आद्यानां चतुर्णां पंचमे परे मध्ये यमो नाम पूर्वसदृशो वर्णः प्रातिशाख्ये प्रसिद्धः इति सिद्धान्तकौमुद्याम् उक्तम्। पलिक्नीः, चक्नतुः, अग्निः, घ्नन्ति इति चत्वारि उदाहरणानि सिद्धान्तकौमुद्यामेव दत्तानि। तत्र प्रथमस्थले पलिक्नीः इत्यत्र ककार ककार नकाराणां सन्निवेशे मध्ये यः ककारः अस्ति सः यम् इति अभिधीयते। एवम् अन्यत्रापि। एवञ्च यमानुस्वाराणामेव अनुनासिकसंज्ञायां यरोनुनासिकेऽनुनासिको वा इत्यादि विधिप्रदेशेषु ते एव अर्थात् यम संज्ञकाः वर्णाः अनुस्वारश्च एते एव आदेशाः स्युः। अयं दोषः। अतस्तद्वा एवं विद्वनोरनुनासिकः स्यात् इति अनुवादप्रदेशे अप्रतिपत्तिरेव स्यात्। अनुनासिकस्य इत्युक्तौ यदि यमानुस्वाराः गृह्यन्ते कथं ज्ञानं भवेत्? अतः मुखशब्दः उपात्तः। एवञ्च मुखसहितनासिकया उच्चार्यमाणाः इत्युक्तौ यमानुस्वारा न भवन्ति इति कृत्वा नैव दोषः। नासिकाशब्दः यदि न दीयते चेत् तदा मुखवचनोनुनासिकः इति सूत्रमेव स्यात्। तदानीं मुखेन उच्चार्यमाणाः वर्णाः अनुनासिकसंज्ञाः इत्युक्तौ कचटतपानामेव
अनुनासिकसंज्ञापत्तिः ञमगणनानाम् अनुनासिकसंज्ञा न स्यात्। तदानीं किं भवति? पक्वम् इत्यत्र पच धातोः निष्ठाक् प्रत्यये पच्चता इति स्थिते तत्र चकारस्य अनुनासिकसंज्ञायां तस्य अनुदात्तोपदेश वनतितनोत्यादीनाम् इत्यादि सूत्रेण चकारस्य लोपापत्तिः दोषः। एवं वोदनपक् इत्यत्र वोदनं पचति इत्यर्थे वोदन शब्दपूर्वक पच धातोः क्विप्चा इति सूत्रेण क्विप् प्रत्यये वोदनपच् इति स्थिते चकारस्य अनुनासिकसंज्ञायाम् अनुनासिकान्तत्वात् अनुनासिकस्य क्विझलोः इति सूत्रेण दीर्घापत्तिः दोषः। अतः तद्दोषवारणार्थं नासिकाशब्दः उपात्तः। एवञ्च मुखनासिकावचनः अनुनासिकः इति सूत्रं भवति। एवञ्च मुखसहितनासिकया उच्चार्यमाणाः वर्णाः इत्युक्तौ कचटतपादयः न भवन्ति इति कृत्वा तेषाम् अनुनासिकसंज्ञा वार्यते। ञमगणनादिवर्णाश्च मुखसहितनासिकया उच्चार्यमाणा वर्णा भवन्ति इति कृत्वा तेषाम् अनुनासिकसंज्ञा सिद्ध्यति। अतः सूत्रे अस्मिन् मुखशब्दः नासिकाशब्दश्च अवश्यं देयः। वस्तुतः अस्मिन् सूत्रे मुखपदं नावश्यकम्। नासिकावचनोऽनुनासिकः इत्येव सूत्रम् अलम्। तर्हि उभयवचनानां मुखनासिकोभयवचनानाम् अनुनासिकसंज्ञा कथं सिद्ध्यति इति प्रश्नः वर्तते। तत्र प्रासादवासिन्यायेन अत्र उभयवचनानाम् अनुनासिकसंज्ञा सिद्ध्यति इति समाधानम्। कोऽयं प्रासादवासिन्यायः इत्युक्तौ मया विव्रियते। तत्र केचन प्रासादवासिनः वर्तन्ते, केचन भूमिवासिनः वर्तन्ते, केचन उभयवासिनः वर्तन्ते। तत्र ये प्रासादवासिनः ते प्रासादवासिग्रहणेन गृह्यन्ते, ये भूमिवासिनः ते भूमिवासिग्रहणेन गृह्यन्ते, ये उभयवासिनः उभयवासिनः इत्युक्तौ प्रासादवासिनश्च भूमिवासिनश्च ते प्रासादवासिग्रहणेन गृह्यन्ते, एवं भूमिवासिग्रहणेन च गृह्यन्ते। एवमेव अत्रापि केचन वर्णाः मुखवचनाः, केचन नासिकावचनाः, केचन उभयवचनाः। ये मुखवचनाः ते मुखग्रहणेन गृह्यन्ते, ये नासिकावचनाः ते नासिकाग्रहणेन गृह्यन्ते। ये उभयवचनाः भवन्ति ते मुखग्रहणेन गृह्यन्ते, नासिकावचनेनापि गृह्यन्ते। अतः न कोऽपि दोषः। उभयवचनानाम् अनुनासिकसंज्ञा सिद्ध्यति। अतः मुखपदं नावश्यकं, नासिकावचनोऽनुनासिकः इत्यनेनैव अलम्। तर्हि एवं दोषः भवति यमानुस्वाराणामपि अनुनासिकसंज्ञा स्यात् इति। इष्टापत्या परिहारः। तत्र नैव दोषः न प्रयोजनम्। अतः इष्टापत्या परिहारः कृतः महाभाष्ये। अतः अन्ततः नासिकावचनोऽनुनासिकः इत्येव सूत्रेण अलम्। अन्ते अस्मिन् सूत्रे महाभाष्ये अन्योन्याश्रय दोषः आशंकितः परिहृतश्च। इतरेतराश्रयन्तु भवति इति वार्तिकम् आरब्धम्। इतरेतराश्रय दोषः भवति कथम् इत्युक्तौ मुखनासिकावचनोऽनुनासिकः इति सूत्रेण अत्र सतः अनुनासिकस्य अनुनासिकसंज्ञा विधीयते। अनुनासिकसंज्ञया च अनुनासिकत्वं भाव्यते। एवञ्च सतः अनुनासिकस्य अनुनासिकसंज्ञा, अनुनासिकसंज्ञया च अनुनासिकत्वविधानम्। एवञ्च अन्योन्याश्रयः भवति इत्युक्तौ तत्परिहारार्थम् इदं वार्तिकम् उक्तम् अनुनासिकसंज्ञायाम् इतरेतराश्रये उक्तम्।
इतरे अनुनासिकसंज्ञायां यः इतरेतराश्रयः दोषः तत्र उक्तम् इत्युक्तौ इतः प्रागेव समाधानम् अस्ति इति वार्तिकाराणाम् आशयः। सिद्धं तु नित्यशब्दत्वात् इति समाधानम्। अयं विषयः पस्पशान्निकेऽपि प्रस्तुतः इति अस्माभिः मन्तव्यम्। सिद्धे शब्दार्थसम्बन्धे इति वार्तिकेन शब्दानां नित्यत्वं प्रतिपादितम्। अतः अत्र इदानीम् अनुनासिकसंज्ञया नूतनतया अनुनासिकसंज्ञकाः वर्णाः नागच्छन्ति। तत्र अनुनासिकत्वविशिष्टवर्णाः सिद्धा भवन्ति। तत्र अनुनासिकत्वम् अनेन शास्त्रेण ज्ञाप्यते, भाव्यते। अतः शब्दानां नित्यत्वात् प्रकृते इतरेतराश्रयदोषः नास्ति। तर्हि किमर्थं शास्त्रम्? यदि शब्दानां नित्यत्वं तर्हि शास्त्रं किमर्थम् इत्युक्तौ किमर्थं शास्त्रमिति चेत् निवर्तकत्वात् सिद्धम् इति समाधानवार्तिकम्। निवर्तकत्वहेतुना शास्त्रस्य सार्थक्यम् आगतम् इत्याशयः। कथम् इत्युक्तौ आङ् इति स्वीक्रियतां, सः अननुनासिकः प्रसिद्धः वर्तते। आङ्गोनुनासिकश्छन्दसि इति सूत्रेण तत्र अनुनासिकत्वं तत्र विहितं वर्तते। इदानीम् अननुनासिक आङ्गः सर्वत्र अनुनासिकत्वाभावबुद्धिप्रसक्तौ तस्याः बुद्धेः निवृत्तिः अनेन शास्त्रेण क्रियते। आङ्गोनुनासिकश्छन्दति इति शास्त्रेण क्रियते। छन्दसि अनुनासिकत्वबुद्धिः कर्तव्या इत्यर्थः। एवं रीत्या शब्दनित्यत्वेपि शास्त्रवैयर्थ्यं नास्ति। निवर्तकत्वात् शास्त्रस्य सार्थक्यं वर्तते। एवं रीत्या मुखनासिकावचनोनुनासिकः इति सूत्रस्य सम्पूर्णः विषयः महाभाष्यरीत्या मया अध्यापितः।